श्रीगुरुभ्यो नमः। ॐ श्री परमात्मने नमः। श्रीमन्नारायणीयं दशकं 25 श्रीनृसिंहावतारवर्णनम्। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोज भूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणीस्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारं वपुस्ते विभो। किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जत्तवलोग्ररोमविकसद् वर्ष्मा समाजृम्भथाः। तप्तस्वर्णसवर्णघूर्णगतिरूक्षाकं सटाकेसरा प्रोत्कम्पप्रनिकुम्भिताम्बरमहो जीयात्तवेदं वपुः। व्याप्तव्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वानिर्गमदृश्यमानसुमहा दंश्रायुगोड्डामरम्। उत्सर्वद्विलिद्भङ्गभीषणहनुं ह्रस्वस्थवीयस्तरा ग्रीवं पीवरदोष्यतोद्गतनख क्रूरांशुदूरोल्बणम्। व्योमोल्लङ्घि घनाघनोपमघना प्रध्वाननिर्धाविता स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः। नूनं विष्णुरयन्निहन्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमृधुता दोर्भ्यां पृथुभ्याममुम्। वीरो निर्गलितोऽथ खड्गफलकौ गृह्णान् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो। भ्राम्यन्तन्दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि। निर्भिन्दन्नधिगर्भनिर्भरगलद्रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटले चाख्याद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ। तावन्मांसवपाकराळवपुषं घोरां त्रमालाधरं त्वां मध्ये सभमिद्धरोषमुषितं दुर्वारगुर्वारवम्। अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषता। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माग्नया बालके प्रह्लादे पदयोर्नमत्यपभयो कारुण्यभाराकुलः। शान्तस्त्वङ्करमस्य मूर्ध्नि समधाः स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निथवरं लोकाय चानुग्रहम्। एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिधा श्रुत्वन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते
तत्तादृङ्मिखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां కృష్ణ. శ్రీ నృసింహావతార వర్ణనము అను 25వ దశకం సమాప్తం. సప్తమ స్కంధ పరిచ్ఛేదము సమాప్తం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. శ్రీహరే నమః. రమారమణ గోవింద గోవింద. శ్రీకృష్ణార్పణమస్తు.